ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणम् अष्टमस्कन्धः अथ द्वितीयोऽध्यायः। श्रीशुक उवाच आसीत् गिरिवरो राजं स्त्रीकूट इति विश्रुतः क्षीरोदेनावृतः श्रीमान् योजनायुतमुच्छ्रितः तावता विस्तृतः पर्यक्त्रिभिः शृङ्गैः प्रयोनिधिं दिशः खं रोचयन्नास्ते रौप्यायस हिरणमयैः अन्यैश्च ककुभः सर्वा रत्नधातो विचित्रितैः नानाद्रुमलता गुल्मैर्निर्घोषैर्निर्झराम्भसां सचावनिज्यमानाङ्घ्रिः समन्तात्पय ऊर्मिभिः करोति श्यामलां भूमिं हरिन्मरकतास्मभिः सिद्धचारण गन्धर्व विद्याधर महोरगैः किन्नरैरप्सरोभिश्च क्रीडद्भिर्जुष्टकन्धरः यत्र सङ्गीतसन्नादैर्नदद्गुहममर्षया अभिगर्जन्ति हरय श्लाघिनः परशङ्कया नानारण्यपशुव्रात सङ्कुलद्रोण्यलङ्कृतः चित्रद्रुमसुरोद्यान कलकण्ठ विहङ्गमः सरित्सरोभिरच्छोदैः पुलिनैर्मणिबालुकैः देवस्त्रीमज्जनामोद सौरभाम्बनिलैर्युतः तस्य द्रोण्यां भगवतो वरुणस्य महात्मनः उद्यानमृतुमन्नाम आक्रीडं सुरयोषितां सर्वतोऽलङ्कृतं दिव्यैर्नित्यं पुष्पफलद्रुमैः मन्दारैः पारिजातैश्च पाटलाशोकचम्पकैः चूतैः प्रियालैः पनसैराम्रैराम्रातकैरपि क्रमुकैर्नालिकेरैश्च खर्जूरैर्बीजपूरकैः मधुकैः सालतालैश्च तमालैरसनार्जुनैः अरिष्टोदुम्बरप्लक्षैर्वटैः किं सुखचन्दनैः पिचुमन्दैः कोविदारैः सरलैः सुरदारुभिः द्राक्षेक्षूरम्भाजम्बूभिर्बदर्यक्षाभयामलैः बिल्वैः कपित्थैर्जम्बीरैर्वृतो भल्लातकादिभिः तस्मिन् सरःसु विपुलं लसत्काञ्चनपङ्कजं कुमुदोत्पलकल्हार शतपत्रश्रियोर्जितम् मत्त षट्पदनिर्घुष्टं शकुन्तैश्च कलस्वनैः हंसकारण्डवाकीर्णं चक्राह्वैः सारसैरपि जलकुक्कुटको यष्टि दात्यूह कुलकूजितं मत्स्यकच्छपसञ्चार चलत्पद्मरजः पयः कदम्बवेतसनलनीपवञ्जुलकैर्वृतम् कुन्दैः कुरबकाशोकैः शिरीषैः कुटजेङ्गुदैः कुब्जकैः स्वर्णयूथिभिर्नागपुन्नागजातिभिः मल्लिकाशतपत्रैश्च माधवीजालकादिभिः शोभितं तिरजैश्चान्यैर्नित्यर्तुर्भिरलं द्रुमैः तत्रैकदा तद्गिरिकाननाश्रयः करेणुभिर्वारणयूथपश्चरन् सकण्टकान् कीचकवेणुवेत्रवद् विशालगुल्मं प्ररुजन् वनस्पतीन् यद्गन्धमात्रात् हरयो गजेन्द्रा व्याघ्रादयो व्यालमृगाः सखड्गाः महोरगाश्चापि भयाद्रवन्ति सगौरकृष्णः सरवाश्चमर्यः वृकाबराः मैसर्क्षशल्या गोपुत्सशालावृकमर्कटाश्च अन्यत्र क्षुद्रा हरिणः ससादयश्चरन्त्यभीता यदनुग्रहेण सघर्मतप्तः करिभिः करेणुभिर्वृतो मदच्युत्कलभैरनुद्रुतः गिरिं गरिम्णा परितः प्रकम्पयन् निषेव्यमाणो लिकुलैर्मदाशनैः सरोनिलं पङ्कजरेणुरूसितं जिघ्रन् विदूरान्मदव्यूहलेक्षणः वृतः सयूथेन त्रिशार्दितेन तत् सरोवराभ्यासमथागमद्रुतं विगाह्य तस्मिन्नमृताम्बुनिर्मलं हेमारविन्दोत्पलरेणुवासितं
पपौनिकामं निजपुष्करोद्धृत मात्मानमद्भिस्नपयन् गतः क्लमः स्वपुष्करेणोद्धृतशीकराम्बुभिर्निपाययन् संस्नपयन्यथा गृहे गृणीकरेणुः कलभांस दुर्मदो नाचष्टकृत्स्रं कृपणो जमायया तं तत्र कश्चिन्नृपदैव चोदितो ग्राहो बलीयां शरणेरुषाग्रहीत् यदृच्छयैवं व्यसनं गतो गजो यथा बलं सोऽति बलो विचक्रमे तथा तुरं यूथपतिं करेण वो विकृष्यमाणं तरसा बलीयसा विचोक्रुशुर्दीनधियो परे गजाः पार्ष्णिग्राहस्तारयितुं न चाशकन् नियुध्यतोरेवमिवेन्द्रनक्रयोर्विकर्षतोरन्तरतो बहिर्मिथः समःसहस्रं व्यगमन्महीपते सप्राणयोश्चित्रममं सतामराः ततो गजेन्द्रस्य मनोबलौजसां कालेन दीर्घेण महानभूद्व्ययः विकृष्यमाणस्य जले वसीदतो विपर्ययोऽभूत् सकलं जलौकसः इत्थं गजेन्द्रः स यदापसङ्कटं प्राणस्य देहि विवशो यदृच्छया अपारयन्नात्मविमोक्षणे चिरं दद्याभिमां बुद्धिमथाभ्यपद्यत नमामि मे ज्ञातय आतुरं गजाः कुतः करिण्यः प्रभवन्ति मोचितुं ग्राहेण पाशेन विदातुरावृतो प्यहं च तं यामि परं परायणं यः कस्सनेशो बलिनोऽन्तकोरगात् प्रचण्डवेगादभिधावतो मृषं भीतं प्रपन्नं परिपाति यद्भयान् मृत्युः प्रधावत्यरणं तमीमहि। स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे मन्वन्तरानुवर्णने गजेन्द्रोपाख्याने द्वितीयोत्सवार्यं तस्य श्रीकृष्णार्पणमस्तु।